दशमस्कन्धः अथाशीतितमोऽध्यायः 80th chapter from श्लोका 1. राजोवाच भगवन्यानि च अन्यानि मुकुन्दस्य महात्मनः वीर्याणि अनन्तवीर्यस्य श्रोतुमिच्छामहे प्रभो। श्रुत्वा सकृत् ब्रह्मण्युत्तमश्लोकसत्कथाः विरमेत विशेषज्ञो विषण्णः काममार्गणैः तावाज्ञया तस्य गुणान् गृणीते करौ च तत्कर्म करौ मनश्च स्मरेद्वसन्तं स्थिरजङ्गमेषु शृणोति तत्पुण्यकथा सकर्णः शिरस्तु तस्योभयलिङ्गमाने शिरस्तु तस्योभयलिङ्गमानमे तदेव यत् पश्यति तद्धि चक्षुः अंगानि विष्णोरथ तज्जनानां पादोदकं यानि भजन्ति नित्यम् सूत उवाच विष्णुरातेन सम्पृष्टो भगवान् बादरायणिः वासुदेवे भगवती निमग्नहृदयो ब्रवीत् श्रीशुक उवाच कृष्णस्यासीत् सखा कश्चित् ब्राह्मणो ब्रह्मवित्तमः
विरक्त इन्द्रियार्थेषु प्रशान्तात्मा जितेन्द्रियः ब्राह्मणो ब्रह्मवित्तमः यदृच्छयोपपन्नेन वर्तमानो गृहाश्रमी तस्य भार्या कुचैलस्य क्षुक्षामा च तथाविधा पतिव्रता पतिं प्राह म्लायता वदनेन सा दरिद्रासीदमाना सा वेपमानाभिगम्य च ननु ब्रह्मन् भगवतः सखा साक्षात् श्रियः पतिः ब्रह्मण्यश्च शरण्यश्च भगवान् सात्वतर्षभः तम् उपैहि महाभागसाधूनां च परायणम् दास्यति द्रविणं भूरि सीदते ते कुटुम्बिने आस्ते धुना द्वारवत्यां भोजवृष्टि अन्धकेश्वरः स्मरतः पादकमलम् आत्मानम् अपि यच्छति किं यत्तकामान् भजतः नात्यभीष्टान् जगद्गुरुः स एवं भार्यया विप्रो बहुशः प्रार्थितो मृदु अयं हि परमो लाभ उत्तम श्लोक दर्शनम्
इति संचिन्त्य मनसा गमनाय मतिं दधे संचिन्त्य मनसा गमनाय मतिं दधे इति संचिन्त्य मनसा गमनाय मतिं दधे अप्यस्त्युपायनं किञ्चित् गृहे कल्याणि दीयताम् पायनं किञ्चित् गृहे कल्याणि दीयताम् अप्यस्य पायनं किञ्चित् गृहे कल्याणि दीयताम् इति संचिन्त्य मनसा गमनाय मतिं दधे अप्यस्य पायनं किञ्चित् गृहे कल्याणि दीयताम् याचित्वा चतुरो मुष्टीन् विप्रान् पृथुकतण्डुलान् आचित्वा चतुरो मुष्टीन् विप्रान् पृथुकतण्डुलान् याचित्वा चतुरो मुष्टीन् विप्रान् पृथुकतण्डुलान् शैलखण्डेन तान् बद्ध्वा भर्त्रे प्रादादुपायनम् शैलखण्डेन तान् बद्ध्वा भद्रे प्रादादुपायनम् शैलखण्डेन तान् बद्ध्वा भद्रे प्रादादुपायनम् याचित्वा चतुरो मुष्टीन् विप्रान् पृथुकतण्डुलान् शैलखण्डेन तान् बद्ध्वा भद्रे प्रादादुपायनम् तथा नादाय विप्राज्ञः प्रययौ द्वारकां किल नादाय विप्राभ्यः प्रययो द्वारकान् किल नादाय विप्राभ्यः प्रययो द्वारकान् किल कृष्णसन्दर्शनं मह्यं कथं स्यात् इति चिन्तयन् कृष्णसन्दर्शनं मह्यं कथं स्यादिति चिन्तयन् कृष्णसन्दर्शनं मह्यं कथं स्यादिति चिन्तयन् नादाय विप्राभ्यः प्रययो द्वारकान् किल कृष्णसन्दर्शनं मह्यं कथं स्यादिति चिन्तयन् त्रीणि गुल्मान्यतीयाय त्रिस्तः कन्यास्तक्षाश्च सत्विजः श्रीगुल्मान्यतीयाय तिस्रः कक्षाश्च सत्विजः श्रीगुल्मान्यतीयाय तिस्रः कक्षाश्च सत्विजः विप्रो गम्यान्धकविष्टीनां गृहेषु अच्युतधर्मिणाम् गम्यान्धकवृष्णीनां गृहेषु अच्युतधर्मिणाम् विप्रागम्यान्धकवृष्णीनां गृहेषु अच्युतधर्मिणाम् श्रीगुल्मान्यतीयाय तिस्रः कक्षाश्च सत्विजः विप्रो गम्यान्धकवृष्णीनां गृहेषु अच्युतधर्मिणाम् गृहं वयष्टसहस्राणां महिषीणां हरे द्विजः विवेशैकतमं श्रीमत् ब्रह्मानन्दं गतो यथा ब्रह्मानन्दं गतो यथा विवेशैकतमं श्रीमत् ब्रह्मानन्दं गतो यथा धरं ज्येष्ठसहस्राणां महिषीणां हरेर्द्विजः विवेशैकतमं श्रीमत् ब्रह्मानन्दं गतो यथा तं विलोक्याच्युतो दूरात् प्रिया पर्यङ्कमास्थितः योग्याच्युतो दूरात् प्रियापर्यङ्कमास्थितः तं विलोक्याच्युतो दूरात् प्रियापर्यङ्कमास्थितः सहसोत्थाय चाभेत्य दोर्भ्या पर्यग्रहीन्मुदा सहसोत्थाय चाभ्येत्य दोर्भ्यां पर्यग्रहीन्मुदा सहसोत्थाय चाभ्येत्य दोर्भ्यां पर्यग्रहीन्मुदा विलोक्याच्युतो दूरात् प्रियापर्यङ्कमास्थितः सहसोत्थाय चाभ्येत्य दोर्भ्यां पर्यग्रहीन्मुदा सख्युः प्रियस्य विप्रशेः अङ्गसङ्गातिनिर्वृतः प्रियस्य विप्रशेः अङ्गसङ्गातिनिर्वृतः सख्युः प्रियस्य विप्रशेः अङ्गसङ्गातिनिर्वृतः प्रीतो व्यमुञ्चत् अबिन्दून् नेत्राभ्यां पुष्करे क्षणः प्रीतो विमुञ्चत् अबिन्दून् नेत्राभ्यां पुष्करे क्षणः प्रीतो विमुञ्चत् अबिन्दून् नेत्राभ्यां पुष्करे
विप्रविशेः अङ्गसकुलादिनिर्वृतः अथोपवेश्य पर्यङ्के स्वयं सख्युः समर्हणम् उपहृत्यावनिज्यास्य पादोपादावने जनीः अथोपवेश्य पर्यङ्के स्वयं सख्युः समर्हणम् उपहृत्यावनिज्यास्य पादोपादावने जनीः अग्रही चिरसा राजन् भगवान् लोकपावनः व्यलिम्पद्दिव्यगन्धेन चन्दना गुरुकुङ्कुमैः धूपैः सुरभिर्मित्रम् प्रदीपावलिभिर्मुदा अर्चित्वा आवेद्य ताम्बूलं गां च स्वागतमब्रवीत् कुचैलं मलिनं क्षामं द्विजं धमनि सन्ततम् देवी पर्यचरत् साक्षात् चामरव्यजनेन वै अन्तःपुरजनो दृष्ट्वा कृष्णेनामलकीर्तिना विस्मितो अभूततिः प्रीत्या अवधूतं सभाजितम् किमनेन कृतं पुण्यम् अवधूतेन भिक्षुणा श्रिया हीनेन लोकेऽस्मिन् गर्हितेनाधमेन च योऽसौ त्रिलोकगुरुणा श्रीनिवासेन संभृतः पर्यङ्कस्थां श्रियं हित्वा परिष्वक्तोऽग्रजो यथा
पर्यङ्कस्वां श्रियं हित्वा परिष्वक्तोऽग्रजो यथा योऽसौ त्रिलोकगुरुणा श्रीनिवासेन संहृतः पर्यङ्कस्वां श्रियं हित्वा परिष्वक्तोऽग्रजो यथा कथयाञ्चक्रतुर्गाथाः पूर्वा गुरुकुले सतोः गाथाः पूर्वा गुरुकुले सतोः कथयाञ्चक्रतुर्गाथाः पूर्वा गुरुकुले सतोः आत्मनो ललिता राजन् करौ गृह्य परस्परम् ललिताराजन्तरो गृह्य परस्परम् आत्मनो ललिताराजन्तरो गृह्य परस्परम् कथयाञ्चक्रतुर्गाथाः पूर्वा गुरुकुले सतोः आत्मनो ललिताराजन्तरो गृह्य परस्परम् श्री हरये नमः हरे नमः श्री हरये नमः गोपिका जीवनस्मरण